Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yoga, Shlokas 19 and 20. Yayenam veti hantaram, yaschainam manyate hatam, ubhautau navijanitaha, nayam hanti nahanyate, najayate mriyate va kadachit, नायं भूत्वा भविता वान भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे ययेनं वेत्ति हन्तारं यश्चैनं मन्यते हतं उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे हरिः ओम्।